आरोके ते निपतति पुरा सा बलिव्याकुला वा मत्सादृश्यं विरहतनुवा भावगम्यं लिखन्ति पृच्छन्ति वा मधुरवचना सालिकां पञ्जरस्थां कच्चित् भर्तु स्मरसि रसिके त्वं हितस्य प्रियेति। नवतितमः श्लोकः इदानीं द्वाविंशतितमः अस्मिन् पुस्तके तु नवतितमः अनन्तरश्लोकः। आलोके ते निपतति पुरा सा बलिव्याकुला वा मत्सादृश्यं विरह तनु वा भावगम्यं लिखन्ति पृच्छन्ति वा मधुरवचना सारिकां पञ्जरस्थां कच्चित् भर्तुः स्मरसि रसिके त्वं हि तस्य प्रियेति प्रिया इति। अत्र ते आलोके पुरा निपतति, ते आलोके पुरा निपतति नाम भवतः प्रकाशे नाम भवतः दृष्टौ, आलोको नाम दृष्टिः, भवद्दृष्टौ पुरा निपतति इत्युक्ते निपतिष्यति इत्यर्थः। पुरा इति शब्द संयोगे ऋट् लकार स्थाने लट् लकारः प्रयोक्तव्यः। पुरा निपतति इत्युक्ते पुरा निपतति इज इक्वल टू निपतिष्यति, पुरा गच्छति इज इक्वल टू गमिष्यति, पुरा पश्यति इज इक्वल टू द्रक्ष्यति। पुरा किमपि सूत्रं वर्तते पश्यतु, यावत् पुरा निपातयोर् लट्, यावत् पुरा निपातयोर् लट् इति सूत्रेण अत्र लट् लकारः नाम एवं गच्छतः भवतः तावत् यदा भवान् तत्र मद्गृहस्य पार्श्वं गच्छति तदा मम पत्नी एतासु अवस्थासु यस्यां कस्याञ्चित् अवस्थायां भवितुमर्हति इति कतिचन अवस्थाः वर्णयति। नाम एवं वा अस्यां स्थितौ वा भवेत्, अस्यां वा स्थितौ भवेत्, एवं वा भवेत्, एवं वा भवेत् इति विकल्पान् प्रदर्शयति। वा इति शब्दः विकल्पार्थकः। वा इति वस्तुतः यद्यपि वयं कदा कदाचित् प्रश्नार्थकतया वयं प्रयुञ्जुमहे, प्रश्नार्थकत्वं वा इत्यस्य नास्ति, प्रयोगः कर्तुं शक्यते, परन्तु वा शब्दः विकल्पार्थकः। किम् इत्येव वचनं ओ गच्छसि किम् इति प्रश्नकरणमेव उत्तमं, गच्छति वा इति प्रश्नकरणं द्वितीयं, यतोहि विकल्पतया प्रश्नकरणमेव भवति। ते आलोके पुरा निपतति इत्युक्ते तव आलोके तव दृष्टौ भविष्यति पतिष्यति। कथं सा पतिष्यति? सा बलिव्याकुला वा, सा बलिव्याकुला वा निपतिष्यति। बलिव्याकुला नाम बलिषु व्याकुला, बलिहरणे, बलिः नाम अत्र कतिचन व्रतादि पूजादि सर्वं बलिशब्देन स्वीक्रियते। बलि व्रत दीक्ष देवताराधनेषु व्रतेषु नियमेषु प्रायः विरहावस्थायाम् अधिकाधिक पूजादिकं कुर्वन्ति स्त्रियः, तस्मात् बलिव्याकुला वा भवेत्। यस्मिन् क्षणे भवान् तां द्रक्ष्यति तस्मिन् क्षणे सा भवितुमर्हति बलिव्याकुला। अथवा मत्सादृश्यं विरहतनु वा भावगम्यं लिखन्ति। विरहतनु विरहेण अतिसूक्ष्मतां गतं शरीरं यस्याः तादृशी भूत्वा विरहतनु भावगम्यं मत्सादृश्यं मम सादृश्यं नाम मम आकारस्य सदृश आकारं लिखन्ति वा भवितुमर्हति। परन्तु अहं मां कथं लेखिष्यति? यदा मां सा दृष्टवती तदानीं येन प्रमाणेन अहम् आसं तेन प्रमाणेन इदानीं सा न लिखेत्। भावगम्यं विरहतनु मत्सादृश्यं लिखन्ति।
विरहेण तनुतां गतं सूक्ष्मतां गतं यत् मद्रूपम् परन्तु विरहेण तनुतां गतं यत् मद्रूपं तद्रूपं सा न दृष्टवती खलु कथम् अदृष्ट्वा लेखिष्यति इत्युक्ते भावगम्यम् भावेन ओ मम प्रियः मम विरह कारणात् एतावान् क्षीणः भवितुमर्हति इति स्वकीय भावनया यत् मम रूपं तस्याः मनसि आगच्छति तनुरूपं सूक्ष्मं कृशं रूपं तद्रूपं लिखन्ति वा स्यात् यदा भवान् तत्र निविश्यति विरह भावगम्यं विरहतनु मत्सादृश्यं मत्सादृश्यम् इत्यस्य भावगम्यं विरहतनु इति विशेषणद्वयं नाम विरहेण तनु भावगम्यं भावेन दृष्टं न तु चक्षुषा दृष्टं दूरदेशस्तत्वात् भावेन दृष्टं विरहतनु विरहेण सूक्ष्मं यत् मत्सादृश्यं मम सादृश्यं वर्तते परन्तु मम छाया तत्र भवेत् मम सादृश्यं तत् लिखन्ति वा निपतेत् भवतः दृष्टौ सा भवेत् सा पतेत् दिस इज सेकंड पॉसिबिलिटी थर्ड पॉसिबिलिटी पृच्छन्ति वा मधुरवचनां सारिकां पंजरस्थां मधुरवचना इत्यपि भवितुमर्हति सारिकां पंजरस्थां पंजरस्थां पंजरे बन्धने स्थापितां सारिकां पक्षिविशेषः ये पक्षिणः मनुष्याः इव लघु लघु आलापान् कर्तुं प्रभवन्ति इति कवयः वर्णयन्ति तां पंजरस्थां सारिकां मधुरवचना भूत्वा अत्यन्त प्रेम्णा अत्यंत मधुर वाग्भिः पृच्छन्ति वा स्यात् किं पृच्छन्ति स्यात् रसिके कच्चित् भर्तुस्मरसि इति पृच्छन्ति स्यात् हे रसिके शारिके कच्चित् कच्चित् नाम कच्चित् सर्गः इति रामायणे एकः सर्गो वर्तते कच्चित् सर्गः भरतं यदा भगवान् रामचन्द्रः चित्रकूटे पश्यति तदानीं समग्र शब्दः समग्र सर्गः कच्चित् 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 इत्येव आरभ्यते कच्चित् सर्गः इत्येव कच्चित् नाम किम् इत्यर्थः होप् कच्चित् होप् इत्यर्थे एवं करोति भरतं पृच्छति सम्यक् रूपेण प्रजापालनं करोति वा अतन्द्रितो भूत्वा उत्तिष्ठति वा न वा प्रजानां योगक्षेमं पश्यति पितॄणां सेवां करोति वा न वा इत्यादि बहुविध शतशः प्रश्नाः सन्ति कच्चित् सर्गः इति तत्र अनेके राजधर्माः अपि परोक्षतया उपवर्णिताः सन्ति कच्चित् भर्तुस्मरसि अत्र भर्तुस्मरसि इत्यत्रापि व्याकरणविशेषो वर्तते तत्र भर्तारं स्मरसि इति न वक्तव्यं भर्तुः स्मरसि इति कच्चित् कामप्रवेदने इत्यमरः अधिगर्थद येषां कर्मणि इति कर्मणि षष्ठी भर्तारं स्मरसि किम् इत्यर्थः कच्चित् कामप्रवेदने कामप्रवेदनं नाम तदेव ज्ञानं यथेच्छ ज्ञानं होपफुल्ली good translation hope you are doing this hope you are doing this इति कच्चित् सर्गः काम प्रवेदनमिति अमरे कच्चित् काम प्रवेदन इति अमरकोशः भर्तुः स्वामिनः स्मरसि किम् स्वामिनं स्मरसि किम् इत्यर्थे स्वामिनः स्मरसि किम् इति तत्र विशेषतया द्वितीयार्थे षष्ठी सूत्रेण विशेषसूत्रेण विहिता वर्तते तत्र इदानीं गन्तुं समयावकाशो नास्ति एतावत् पर्यन्तं स्मरति भर्तुः इति षष्ठी एव न तु परन्तु अर्थः कर्म भर्तुः स्मरसि भर्तारं स्मरसि किम् इति मधुरवचना भूत्वा पृच्छन्ति किमर्थं शुकं भर्तारं स्मरसि इति पृच्छति इत्युक्ते त्वं हि तस्य प्रिया त्वं सारिकां वदति त्वं हे सारिके त्वं तस्य प्रिया असि
तस्य नाम भर्तुः त्वम् अतीव प्रिया वर्तते, मदपेक्षयापि कदाचित् प्रिया वर्तते, तर्हि इदानीं भवती किं तं स्मरति अथवा न वा इति पृच्छन्ति वा स्यात्। एतेषु प्रकारेषु यस्मिन्नपि कस्मिन् प्रकारे सा मम पत्नी तत्र अलकायां भवता दृष्टा भवेत् इति कथ्यते। आलोके ते निपतिति पुरा सा बलिव्याकुला वा मत्सादृश्यं विरहतनुवा भावगम्यं लिखन्ति पृच्छन्ति वा मधुरवचना सारिकां पञ्जरस्थां कच्चित् भर्तु स्मरसि रसिके त्वं हि तस्य प्रियेति। अत्र बहुविध व्याकरण विशेषाः सन्ति। उत्संगे वा मलिनवसने सौम्य निक्षिप्य वीणाम् अथवा चतुर्थ प्रकारः एवमपि सा कदाचित् भवता दृश्येत। उत्संगे वा मलिनवसने, वसनम् अत्यंत शोभायमानं वसनं न धृतवती स्यात्। मलिनवसना एकवेणीधरा इत्यादि वर्णनानि अत्र सुन्दरकाण्डे सीतामातुः वर्णनं करोति वाल्मीकिः। एकः समग्र सर्गः वर्तते। तत्रैव आम्नायानाम् अयोगेन विद्यां प्रसिथिलामिव, आम्नायानाम् अयोगेन विद्यां प्रसिथिलामिव स्थितां सीतां द्रक्ष्यसि इति तत्र उपमानानि दत्तानि, शतशः उपमानानि दत्तानि। एक उपमायाः तत्तादृशं सौन्दर्यं तत् स्मारयति। एवमेव यदा हनुमान् तत्र गच्छति एवं सीता भवितुमर्हति इति रामायणे यत् लिखितं तद्वत् यदा भवान् अलकानगरं गच्छति पत्नी एवं भवितुमर्हति इति एष कथयति। सोऽपि सर्गः अवश्य पठनीयः। सुन्दरकाण्डे प्रायः 15-17 हनुमत्चिन्तनं वर्तते। अहं स्मरामि एकवारं पाठितवान्। ततः पूर्वं नाम 15 वा 14 वा मातुः वर्णनं तत्र बहु विलक्षणं भवति। सीतां वयं नेत्राभ्यां द्रष्टुं प्रभवामः तथा वर्णयति वाल्मीकिः। वस्तुतः मार्गदर्शी महर्षि। तत्र समुद्रोल्लङ्घनवर्णनमपि तथा सिद्धता समुद्रोल्लङ्घनवर्णनम् अपि वर्तते। कालिदासः अपि समुद्रोल्लङ्घनवर्णनं करोति रघुवंशे। बहु सुन्दरं वर्णयति। सर्वत्र वाल्मीकिनम् अनुसृत्य गत्वा किञ्चित् स्वकीयां, अतएव मणौ वज्रसमुत्कीर्णे सूत्रस्यैवास्ति मे गतिः इति लिखति। अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः, अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिः वाल्मीकिः। मणौ वज्रसमुत्कीर्णे सूत्रस्यैवास्ति मे गतिः। मणिः रघुवंशः, वज्रेण वाल्मीकिना आल्रेडी तत्र प्रवेशमार्गः कल्पितः। मणौ मणिः लघुना प्रयत्नेन छेत्तुं न शक्यते। मणिः कठिनः भवति खलु, तस्य छेदनार्थं वज्रमेव। अन्यथा मणिरूप रघुवंश वर्णनं कर्तुम् अहं न समर्थः। तत् वाल्मीकिरेव अन्तः प्रवेष्टुं शक्नोति। मणौ पश्यन्तु कियत् सुन्दरतया वर्णयति। मणौ वज्रसमुत्कीर्णे, वज्रेण वाल्मीक्यादि महर्षिभिः उत्कीर्णम् अभवत्, प्रविष्टम् अभवत्, छिन्नम् अभवत्, रन्ध्रः तत्र कृतो वर्तते। इदानीं मम गमनं सरलम्। मणौ वज्रसमुत्कीर्णे सूत्रस्यैव अस्ति मे गतिः। अहं सूत्रस्थानीयः, सरलतया अन्तः गत्वा हारं करोमि इति रघुवंशे कथयति। मणौ वज्रसमुत्कीर्णे अथवा कृतवाग्द्वारे वंशेऽस्मिन् पूर्वसूरिभिः मणौ वज्रसमुत्कीर्णे सूत्रस्यैवास्ति मे गतिः। कालिदासस्य गरिमा तदेव। अतएव महाकविर्जातः। अहमिति अहङ्कारः सः लोके बहुकालं यावत् अवस्थातुं न शक्नोति। अस्तु, उत्संगे वा मलिनवसने, मलिनवसनयुक्ते उत्संगे, उत्संगो नाम ऊरौ, निक्षिप्य वीणां निक्षिप्य
मद्गोत्राङ्कं विरचित पदं गेयमुद्गातु काम मद्गोत्राङ्कं मम यत् गोत्रं वर्तते मम यत् नाम वर्तते तन्नामाङ्कितं विरचित पदं किञ्चित् कंपोजिशन कृत्वा पदानि विरचय्य गेयम् उद्गातु काम उद्गातुम् इच्छति इच्छति तस्यां वा अवस्थायां भवान् तां द्रष्टुं शक्नुयात् परन्तु उद्गातु काम तन्त्रीम् आर्द्रां नयन सलिलैः तावता नयनेभ्यः नयनयोः नयनाभ्याम् अश्रूणि निपतन्त्येव मद्गोत्राङ्कित गेयस्य स्मरणमात्रेण नयनयोः अदम्य अश्रुप्रवाहो भवति तेन अश्रुप्रवाहेण तत्र तन्त्रयः तन्त्रीया वर्तते सा आर्द्रतां गता तन्त्रीम् आर्द्रां तन्त्रीं नयनसलिलैः नयनोत्पन्नैः जलैः बाष्पैः आर्द्रीभूतां तन्त्रीं कथञ्चित् सारयित्वा नाम वादनतः प्राक् किञ्चित् तस्य एतत् सर्वं कुर्वन् सारयित्वा भूयो भूय स्वयमपि कृतां मूर्छनां विस्मरन्ति स्वयं कृतां मूर्छनामपि स्वयं विस्मरति नाम पूर्व एकां मूर्छनां करोति एकमूर्छनायाः अनन्तरं द्वितीयमूर्छनायां मूर्छना स्वीकरणीया परन्तु द्वितीयमूर्छना नाम किञ्चित् सङ्गीतशास्त्रसिद्धं तत् पदं वर्तते आरोहण अवरोहण क्रमे मूर्छनानि इति कथयन्ति येन यस्यां श्रुतौ यस्मिन् ताले यस्मिन् रागे आरम्भः कृतः तद् विस्मृत्य रागान्तरे तालान्तरे प्रकारान्तरे गच्छति कुतः स्थिरता नास्ति विरह विक्लम्बवशात् उत्संगे वा मलिनवसने उत्संगे वीणां निक्षिप्य मद्गोत्राङ्कं मम नाम्ना अंकितं मम नाम्ना गोत्रं नामापि भवति गोत्रमपि भवति गोत्रेण अंकितं विरचित पदं योजित पदम् एकं गेयम् उद्गातुं प्रयत्नं कुर्वती इच्छति कथमपि कथञ्चित् नाम महता कष्टेन नयनसलिलैः आर्द्रां तन्त्रीं बाष्पैः आर्द्रीकृतां वीणातन्त्रीं सारयित्वा कथञ्चित् वादनयोग्यं कृत्वा भूयो भूयः स्वयं कृतां मूर्छनामपि भूयो भूयः विस्मरन्ति स्वेन कृतां पूर्वमूर्छनां द्वितीयक्षणे विस्मरन्ति एवमेव प्रयासं कुर्वती वा भवता द्रष्टुं शक्नुयात् इति अनन्तरं कदाचित् कक्षायां पेण्टर्स् सन्ति चेत् ते चित्रयितुं शक्नुवन्ति शेषान् मासान् विरह दिवस स्थापितस्यावधेर्वा विन्यस्यन्ति भुवि गणनया देहली दत्तपुष्पैः कश्चित् प्रश्नः तत्र गेयम् उद्गातुं कामयति गेयम् उद्गातुं कामयति इति गेयं पूर्वपदे एव अन्वेति खलु तर्हि गेयम् उद्गन्तुं कामयति अनयोः कथम् अन्वयः कार्यः कथं पूर्वपदे कथम् अन्वयति गेयम् उद्गातुं कामयति उद्गातु काम इति समस्तपदं ननु उद्गातु कामः इति तत्र वस्तुतः एक गन्तुकामः द्रष्टुकामः उद्गातुकामः भोक्तुकामः वक्तुकामः इत्यादि अत्र समास इति वक्तुं न शक्यते विलक्षणः प्रयोगः पूर्वपदं तत्र तुमुन्नन्तं वर्तते सुबन्तं नास्ति उद्गातुं कामयते उद्गातुकामः द्रष्टुं कामयते द्रष्टुकामः वक्तुं कामयते वक्तुकामः गन्तुं कामयते गन्तुकामः श्रोतुं कामयते श्रोतुकामः इति पूर्वपदं तुमुन्नन्तं भवति तत्र कामयते इत्यर्थे कामः इति एक विशेष सूत्रं वर्तते इदानीं कदाचित् अहं काम मनसोरपि इति
तुम काममनसोरपि इति मकारलोपः तदेव स्यात्। तुम काममनसोरपि इति मकारलोपः, परन्तु उद्गातुम् उच्चैर्गातुं पश्यतु, उद्गातुम् उच्चैः गातुं कामः यस्याः सा, उद्गातुम् उच्चैः गातुं कामः इच्छा यस्याः, बहुव्रीहि समासः। तत्र उद्गातुं कामः इत्यत्र मकारस्य लोपः विहितः। तुम काममनसोरपि, कामशब्दस्य अनुप्रयोगे मनश्शब्दस्य अनुप्रयोगेपि गन्तुमना, द्रष्टुमना, भोक्तुमना, वक्तुमना इत्यपि वक्तुं शक्यते। मनश्शब्दस्य कामशब्दस्य च अनुप्रयोगे मकारस्य लोपो भवति। एवञ्च उद्गातुं कामः यस्याः सा, अत्र उद्गातुम् इति क्रियायां गेयम् इति द्वितीयान्तम् अन्वयते। गेयम् उद्गातुकामा इति एकसमासशब्दः नास्ति, गेयम् इति द्वितीयान्तं पदम्, उद्गातुकामा इति समस्तं पदम्। गेयम् उद्गातुं कामयते इति। भवतः प्रश्नः एवं भवितुमर्हति, एकदेशान्वयविषये कदाचित् प्रश्नं करोति इति मन्ये। एतादृश एकदेशान्वयः दोष इति प्रायः कथयन्ति, परन्तु प्रयोगानां वैरल्यं नास्ति। बहुप्रयोगाः सन्ति, यावदपेक्षं प्रयोगाः सन्ति। अतः एकदेशान्वयस्य सदोषत्वं परिहर्तव्यं वा इत्यपि विचारः वर्तते, यावच्छक्ति परिहर्तव्यः। परन्तु अत्र एकदेशान्वयः अपरिहार्यः, यतोहि उद्गातुं कामः यस्य अस्ति इति उद्गातुकामः इत्यत्र द्वितीयान्तं तु द्वितीयान्तं पृथगेव अन्येते सर्वदा। ग्रामं गन्तुकामः, पाठं वक्तुकामः, पाठवक्तुकामः इति समासः नास्त्येव। सर्वत्र एतादृश प्रयोगस्थले प्रायः पदत्रयेण सहितः समासः अप्रसिद्धः। पाठवक्तुकामः इति प्रयोगः नास्ति, ग्रामगन्तुकामः इति प्रयोगो नास्ति। ग्रामं गन्तुकामः, पाठं वक्तुकामः, श्लोकं श्रोतुकामः इत्येव प्रयोगः। तस्मात् सोढव्यः। साधु स्मारितो भवान् किं पृच्छति इति मया पूर्वं नावगतमस्ति। मूर्छनां नाम स्वरारोह अवरोहण क्रम, स्वराणां स्थापनाः सान्ताः मूर्छनाः सप्तसप्तही इति संगीतरत्नाकर। किमपि उक्तवन्तः? न, क्षम्यताम्, अहं वदामि गन्तुं तु द्वितीयम् अपेक्षते, अतः गन्तुं तु द्वितीयम् अपेक्षते, अतः गेयं तत् उद्गातुम् इति तुमुन्नन्तः तुमुन्नन्तं वर्तते, तत्र गा धातुः वर्तते, तस्य कर्म आकाङ्क्षायां गेयम् उद्गातुकाम्। शेषान् मासान् विरह दिवस स्थापितस्य अवधेर्वा विन्यस्यन्ति भुवि गणनया देहली दत्त पुष्पैः। नौ एवं वा सा भवितुमर्हति इति प्रकारान्तरेण वर्णयति। देहली दत्त पुष्पैः, देहली नाम गृहस्य प्रवेशमार्गः। देहली दत्त दीपन्यायः इति एकः न्यायो वर्तते। दीपं यदि देहल्यां स्थापयामः, तस्य दीपस्य प्रकाशः प्रकोष्ठद्वयेपि भवति। यन्मध्ये देहली वर्तते उभयतः प्रकाशो भवति। तद्वत् एकं पदं यत्र पूर्वेणापि पदेन अन्वेति, उत्तरेणापि पदेन अन्वेति, तत्र तादृशेषु सन्दर्भेषु देहली दत्तदीपन्यायः इति कथयन्ति। तर्हि देहली दत्त पुष्पैः, देहल्यां प्रकोष्ठ गृहप्रवेश मार्गे सा किं कृतवती, इतोपि भक्तुः आगमने कति मासाः अवशिष्टाः, कति दिनानि अवशिष्टानि इति गणयितुं तत्र अङ्गुली दशैव खलु, अथवा 20। तदूर्ध्वं तु अङ्गुलीनाम् अभावात् सा प्रतिदिनं किं करोति, देहल्याम् एकं पुष्पं तत्र स्थापयति। इतोपि 5 मासाः अवशिष्टाः सन्ति इति 5 पुष्पाणि तत्र स्मारणार्थं
स्थापयन्ती वा स्यात् इति एष उभत् सा किं करोति ईश्वरो जानाति देहली दत्तपुष्पैः देहल्यां दत्तानि पुष्पाणि देहल्यां दत्तानि देहली दत्तानि च तानि पुष्पाणि च देहली दत्तपुष्पाणि तैः देहली दत्तपुष्पैः विरह दिवस स्थापितस्य अवधेः विरह दिवसः तस्मात् यस्मिन् दिने विरहो जातः शापेन यक्षः भूमिं गतः आषाढस्य प्रथमदिवसेन शापानन्तरम् आषाढस्य प्रथमदिवसे मेघसन्दर्शनम् अभवत् शापः कदा इति पुनः रिसर्च् करणीयं तस्मात् दिनादारभ्य तत्र मलिनाथोऽपि प्रथमश्लोके बहु रिसर्च् करोति शेषान् मासान् गणय चतुरः इति तत्र 4 months are not coming in any case they are coming either less or more अतः कथं चतुरो मासान् लोचने मेलयित्वा इति कथं संगच्छते इति बहु टेक्स्चुअल क्रिटिसिजम करोति मलिनाथः प्रथमश्लोके एव परन्तु तत् सर्वं नापेक्षितं विरहावस्थायाम् एवमेव विरहावस्थायां गणनायामपि वैगुण्यं भवति गणनायां परफेक्शन अस्ति चेत् सः माइंड इज ऑल राइट गणनायां वैगुण्यम् अस्ति चेदेव स्वारस्यं भवति विरहदशायां अतः इदानीं कंप्यूटर साइंटिस्ट्स आर नॉट कंपैटिबल हियर दे आर इनकम्पैटिबल सो शेषा विरह दिवसस्य विरह यस्मिन् दिवसे विरहो जातः तस्मात् दिवसात् स्थापितः यः अवधिः उत्तरावधिः तत्पर्यन्तं शेषान् मासान् उत्तर अवधेः कति मासाः अवशिष्टाः सन्ति शेषो नाम आफ्टर माइनसिंग द डिवाइड करणानन्तरं यत् अवशिष्यते सः शेषः इत्युच्यते शेषान् मासान् नाम 1 अथवा 2 or 3 or 4 एकवर्ष शापः तत्र 6 मासाः गताश्चेत् शेषाः 6 मासाः 7 मासाः गताश्चेत् 5 मासाः शेषाः भवन्ति अतः विरह दिवसे स्थापितः यः अवधिः उत्तरावधिः तस्य उत्तरावधेः शेषान् मासान् अवशिष्टान् मासान् भुवि गणनया विन्यस्यन्ति देहली दत्त पुष्पैः देहली दत्त पुष्प द्वारा करणेन भुवि भूमौ गणनया विन्यस्यन्ति नाम देहल्यां पुष्पाणि प्रतिदिनं स्थापनीयानि देहली समर्चनं देहे प्रतिदिनं देहल्यां पुष्पार्चनं कृत्वा दीपमपि कृत्वा देहल्यां दीपस्य अवस्थापनं करणीयमिति अस्माकं संस्कृतिः तत्र पुष्प समर्पण समये एषा गणनया स्थापयति ओ 5 नाम 5 मासाः अवशिष्टाः तथा वा भवितुमर्हति अथवा मत्संगं वा हृदय निहितारम्भमास्वादयन्ति अथवा एतत् सर्वं परित्यज्य हृदय निहितं हृदये विद्यमानं मत्संगं मम संगमं पूर्वं यदा कदाचित् संपन्नं मदीयं संगमं हृदये तु इंप्रेशन वर्तते खलु हृदये स्थापितं यत् मम पूर्व संपन्नं मम समागमं मम सान्निध्यम् आस्वादयन्ति विचेष्टा कुत्रापि विमनस्का भूत्वा वा सा भवितुमर्हति हृदय निहितारम्भं मत्संगम् आस्वादयन्ती वा सा पुरा निपतति भवदृष्टौ पतिष्यति इति श्लोकत्रयेण यदा मेघः स्वकीय गृहं प्राप्नोति तदानीं तस्याः स्वस्य नायिकायाः प्रथमदर्शनावसरे सा कस्याम् अवस्थायां कीदृशं कार्यं कुर्वती भवति भवितुमर्हेत् इति भावनात्मकतया कविः किञ्चित् सूचयति अनुक्तम् अन्यतो ग्राह्यम् एतदपेक्षया यत् अवशिष्टानि भवतां मनस्सु सन्ति चेत् तान्यपि उत्प्रेक्षणीयानि भवन्ति प्रायेण एते रमण विरहेषु अङ्गनानां विनोदाः रमण विरहेषु प्रियस्य विरहावस्थायाम् अङ्गनानां स्त्रीणां
प्रायेण एते विनोदाः भवन्ति प्रायेण एते एव इति न अन्येपि विनोदाः भवितुमर्हन्ति परन्तु एते प्रायेण विनोदाः भवन्ति विनोदः इत्युक्ते लोकभाषासु पृथक् प्रयुज्यते हा विरहस्य अपनयन प्रकारः विनोदः इति नुदधातुः खलु अपनयन प्रकारः विरहापनयन प्रकाराः भवन्ति एन्जॉयमेंट इव न विनोदे तेलुगु भाषायां विनोद शब्दः भिन्नार्थे वर्तते शाकुन्तलेपि विरह विनोदः इति प्रयोगो वर्तते विरहस्य अपनयनम् इत्यर्थे एव संस्कृते प्रयुज्यते शेषान् मासान् अत्र कालयापनोपायाः इति विरह विनोदनं नाम कालयापनोपायाः अत एव भवन्तः एकवारं किञ्चित् व्याख्यानस्य पठनस्य प्रकारम् अवगच्छन्ति चेत् भवतां महान् विशिष्य मल्लिनाथव्याख्यानेषु आनुकूल्यं बहु भवति इतरे सर्वे तथा किञ्चित् कन्फ्यूस् कुर्वन्ति मध्ये मध्ये अधिकमेव क्लेशयन्ति मल्लिनाथः कदाचिदपि न क्लेशयति मल्लिनाथव्याख्यानं स्टाण्डर्ड् व्याख्यानं वर्तते नाम एवमेव व्याख्यानं करणीयं संयमः अपेक्षते संयमः अपि लेखकस्य व्याख्यातुः व्याख्यानकर्तुरपि संयमः अपेक्षते यत्र संयमनं नास्ति तत्र कन्फ्यूषन् आगच्छति संयमेन यावद् वक्तव्यं तावद् वक्तव्यं यत् न वक्तव्यं तन्न वक्तव्यं तत् परिपालनं मल्लिनाथः सम्यक् करोति पुनरेकदा कदाचित् वयं पुनः अन्ते एकं श्लोकं पुनः सव्याख्यानं पठिष्यामः येन भवन्तः शेषान् श्लोकान् शेषान् मासान् शेषान् श्लोकान् स्वयं पठिष्यन्ति इतः परम् एकं होम्वर्क् कर्तुं शक्नुवन्ति वा तर्हि अद्य कक्षा परिसमाप्तौ कतिचन शब्दान् दास्यामि इन् डिफरेंट कांटेक्स्ट लौकिक दैनन्दिनिक व्यवहारोपयोगितया वाक्यानि लेखित्वा दर्शनीयानि अस्तु तर्हि शेषशब्दः कश्चित् नोट् करोतु शेषशब्दस्य प्रयोगं कुर्मः गृहकार्यं न प्रकोष्ठकार्यं इदम् इदानीं प्रकोष्ठे एव गृहम् सव्यापारामहनिन तथा पीडयेन्मद्वियोगः शङ्के रात्रौ गुरुतरशुचं निर्विनोदां सतीन्ते मत्सन्देशैः सुखयितुमलं पश्य साध्वीं निशीथे तामुन्निद्राम् अवनिशयनां सौधवातायनस्थः स्टेप बाय स्टेप तेन किं कर्तव्यं कुत्र स्थातव्यं सर्वं he gives a very great picture in our minds सव्यापाराम् अहनि न तथा पीडयेत् मद्वियोगः सामान्य सरलतया मद्वियोगः मम वियोगः मद्वियोगः षष्ठी तत्पुरुषः मद्वियोगः तथा न पीडयेत् पीडयति परन्तु तथा न पीडयेत् नाम अधिकतया न पीडयेत् कदा अहनि दिवाकाले प्रातःकाले कुतः सव्यापाराम् तत्र दिवाकाले व्यापाराः भवन्ति व्यापारो नाम चेष्टाः व्यापारो नाम पुनः तेलुगु भाषायां बिजिनेस् तन्नास्ति व्यापारो नाम क्रिया सूचनार्थम् आगतः भास्कर महोभागः तत्र भोजनसमये परिवेषणस्य दायित्वं रुचिवर्गस्य अग्रे गच्छामः सायङ्काले कार्याणि अस्माभिरेव सर्वाणि कार्याणि साधनीयानि भवन्ति परस्पर साहाय्यं करणीयम् अहनि दिवाकाले सव्यापारा किञ्चित् व्यापाराणि भवन्ति स्नानं कर्तव्यं किञ्चित् वस्त्रधारणं करणीयं किञ्चित् अन्नादिकमपि पक्तव्यं भोक्तव्यं भोजयितव्यं केपि गृहे ज्येष्ठाः स्युः परिवारजनाः स्युः
व्यापारास्तु भवन्त्येव विशिष्य महिलानां तु व्यापाराः अत्यधिकाः भवन्ति गृहे there are twofold responsibilities for ladies those who are working nowadays द्विगुणितः तेषाम् आयासः गृहेपि आयासः कार्येपि आयासः उभयविधमपि व्यापारं ते सहन्ते स्त्रियः यतोहि ते ताः भवन्ति क्षमायाः स्वरूपभूताः उभयत्रापि उत्तमं कार्यं कुर्वन्ति पुरुषास्तु उभयत्रापि अनुत्तमं कार्यं इति अन्यो विशेषः न वक्तव्यं मद्वियोगः मम यो वियोगः सः अहनि सव्यापारां दिवाभागे चेष्टासहितां तां तथा न पीडयेत् इति सोऽपि चिन्तयति शङ्के मन्ये शङ्के ध्रुवं प्रायो इत्यादि ऊहे ऊहार्थक प्रत्ययः शङ्के रात्रौ गुरुतर शुचं निर्विनोदां सखीन्ते रात्रि समये गुरु शुचं नाम शुच नाम दुःखं शोच गतासु अगतासुश्च नानु शोचन्ति पंडिताः मा शुचः दुःखं मा न कुरु इति भगवतः आदेशो वर्तते खलु तस्मादेव शोकशब्दः आगतः शोकशब्दस्य धातुः शुच् धातुः एवञ्च गुरुतरः गुरुर्वर्तते गुरुः एकवर्षपर्यन्तं रात्रौ गुरुतरः तरप् तमप् प्रत्ययौ कंपैरेटिव डिग्री एंड सुपरलेटिव डिग्री अतः गुरुः गुरुतरः गुरुतमः गुरुतरा शुचु शुचि शब्दः स्त्रीलिङ्गः गुरुतरा शुचु यस्याः तां गुरुतर शुचं गुरुतर शुक् गुरुतर शुचौ गुरुतर शुचः गुरुतर शुचं गुरुतर शुचौ गुरुतर शुचः इति चकारान्त स्त्रीलिङ्ग शब्दः द्वितीय एकवचनान्तः तां रात्रिं गुरुतर शुचं निर्विनोदां पुनः विनोद शब्दः आगतः तर्हि होमवर्क मध्ये विनोद शब्दः भवति बहुवारम् आगतः निर्विनोदां नाम किं विनोदरहितां नाम रात्रौ विनोद उपायाः अपि न सन्ति सारिकापि निद्रिता भवति देहली पुष्पदर्शनस्य नायम् अवसरः बहिर्गन्तुं न प्रभवति अलकापुरी वर्तते पार्श्वे कैलासपर्वतं वर्तते हिमपातः वर्तते एतदस्ति न्यूजर्सी नगरं वर्तते रात्रौ बहिर्गन्तुं प्रभवन्ति किम् इतः परं न प्रभवन्ति हिमपातो भवति अतः विनोदार्थं निश्चय न विद्यन्ते विनोदाः यस्याः सा अथवा न विद्यते विनोद प्रकारः यस्याः रात्रिसमये स्त्रीणां विरह विनोदार्थम् उपायः एव न भवति इति कृत्वा इतः व्यापारः अपि नास्ति विरह विनोदार्थम् उपायोऽपि नास्ति इति कृत्वा रात्रेः अतिवाहनमेव महते क्लेशाय भवति शङ्के रात्रौ गुरुतर शुचम् अत एव गुरुतरा सुक् तदा भवति निर्विनोदां ते सखीं शङ्के ऐ एम् ओन्ली इमेजिनिंग अतः निशीथे सुखयितुम् अलम् तस्मिन्नेव समये रात्रावेव मद्वृत्तान्तं श्रावय न तु दिवाभागे इति कथयति मत्सन्देशैः सुखयितुम् अलम् पश्य साध्वीं निशीथे निशीथे रात्रावेव साध्वीं तां सुखयितुं मत्सन्देशैः मम सन्देशैः मद्विषयकैः सन्देशैः अथवा मया प्रेषितैः सन्देशैः सुखयितुं सुखयति इति नामधातुः सुखशब्दः तस्मात् तुमुन्नन्तं नाम सुखयितुं नाम सुखीकर्तुं सुखं प्रापयितुम् अलं भवान् भवेः समर्थो भवान् भवेः रात्रावेव मत्सन्देशैः सा अत्यधिक सुखं प्राप्नुयात् अतः तर्हि रात्रौ तु सा निद्रां करिष्यति कथम् अहं श्रावयिष्यामि तत्र तस्य निद्राभङ्गो भवति इत्युक्ते नहि नहि ताम् उन्निद्राम् अवनिशयनाम् रात्रौ सा कथं वा निद्रां करिष्यति उन्निद्रा उद्गता अथवा
उद्गता निद्रा यस्याः सा उन्निद्रा बहुव्रीहि समासः नाम निद्रा तु तस्याः गतैव अपि च अवनिशयना पर्यङ्के अपि सा पर्यङ्के सा अद्यत्वे एतेषु दिवसेषु पर्यङ्के सा शयनं न करोति परन्तु भूमावेव शयनं करोति अवनिशयनाम् अवनिः अवनौ भूमौ शयनं यस्याः सां ताम् अवनिशयनाम् उन्निद्राम् उद्गतनिद्रां नाम जागरन्तीं तां सौधवातायनस्थः सौधस्य वातायनं यत् गवाक्षो वर्तते तत्रैव स्थित्वा तत्र गत्वा तत्र दण्डायमानो भूत्वा रात्रावेव निशीथे एव सा सुखयितुम् अलं भवान् समर्थो भविष्यसि इति कथ्यते। अलम् इति शब्दः अत्र समर्थार्थः। साधु तर्हि अत्रैव स्थापयामः। पुनः कदा अस्ति? द्विवादने। अद्यैव अद्य द्विवादने वर्तते। साधु किन्तु अत्र द्विवादने अपरः पाठः इति महोदय।